सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यदिक्तद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामवृत्तस्येशानः यदह्नेनातिरोहति एतावानस्य महिमा अतोज्जायादिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वौ दैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामद् काचनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अपद्भ्रं पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्चके तस्माद्यज्ञात् सर्वहुतः संहृतं वृषदाज्यं पशुभिस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चके तस्माद्यज्ञात् सर्वहुतः रजः सामानि जज्ञिरे छन्दांसजज्ञिरे तस्माद् यजुस्तस्माद् जायत तस्मादश्वा अजायन्त एकेजो भया ततः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथितां व्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरूपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू ततस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोऽब्जौ समवर्तत पद्भ्यां गोमद्दशश्रोत्रात् तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पादे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनियदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हजाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः देवस्य द्वासपितुः